अथ तृतीयोऽध्यायः प्रथमः पादः। प्रत्ययः परश्च आद्युदात्तश्च अनुदात्तौ सुप्पितौ गुप् तिज् किद्भ्यः सन् मान् बध दान् शान्भ्यो दीर्घश्चाभ्यासस्य धातोः कर्मणः समानकर्तृकादिच्छायां वा सुप आत्मनः ह्यच् काम्यच्च उपमानादाचारे कर्तुः क्यं सलोपश्च भृशादिभ्यो भुव्यच्छ्वेर्लोपश्च हलः लोहितादि दाज्भ्यः क्यश् कष्टाय क्रमणे कर्मणो रोमन्थतपोभ्यां वर्तिचरोः वाष्पोष्मभ्यामुद्वमने शब्द वैर कलहाभ्र कण्व मेघेभ्यः करणे सुखादिभ्यः कर्तृवेदनायां नमो वरिवश् चित्रङः क्यच् पुच्छ भाण्ड चीवराणिं मुण्ड मिश्र श्लक्ष्ण लवण व्रत वस्त्र हल कल कृत तूस्तेभ्यो णिच् धातोरेकाचो हलादेः क्रियासमभिहारे यं नित्यं कौटिल्ये गतौ लुप सद चर जप जभ दह दश ग्रीभ्यो भावगर्हायां सत्यापपाश रूप वीणा तूल श्लोक सेना लोम त्वच वर्म वर्ण चूर्ण चुरादिभ्यो णिच् हेतुमति च कण्ड्वादिभ्यो यक् गुपू धूप विच्छि पणि पनिभ्य आयः ऋते रियं कमेर्णिं आयादय आर्धधातुके वा सनाद्यन्ता धातवः स्यतासी लृलुटोः सिब्बहुलं लेटि कास् प्रत्ययादाम मंत्रे लिटि इजादेश्च गुरुमतो नृच्छः दयायासश्च उष विद जागृभ्योऽन्यतरस्यां भी ह्री भ्रीहुवां श्लुवच्च कृञ्चानुप्रयुज्यते लिटि विदाङ्कुर्वन् त्वित्यन्यतरस्याम् अभ्युत्सादयां प्रजनयां चिकयां रमयामकः पावयां क्रियाद्विदा मक्रन्निति छन्दसि चिलिलुङि चिलेः सिच् शल इगुपधा दनिटः क्सः श्लिष आलिङ्गने न दृशः णि श्री द्रु श्रुभ्यः कर्तरि चङ् विभाषा धेट् श्योः गुपेश्छन्दसि नो नयति ध्वनयत्येलयत्यर्दयतिभ्यः अस्यति वक्ति ख्यातिभ्यों लिपि सिचि फश्च आत्मने पदेष्वन्यतरस्यां पुषादि युताद्यल्रिदितः परस्मैपदेषु सर्ति शास्त्यतिभ्यश्च इरितो वा ज्री स्तंभु मृचु म्लुचु ग्रुचु ग्लुचु ग्लुञ्चु षिभ्यश्च क्रि मृ द्रि रुहिभ्यश्छन्दसि चुणते पदः दीप जन बुध पूरि तायिप्यायिभ्योऽन्यतरस्याम् अचः कर्म कर्तरि दुहश्च न रुधः तपोनुतापे च चिण भाव कर्मणोः सार्वधातुके यक् कर्तरि शक् दिवादिभ्यः श्यन् वा भ्राश भ्लाश भ्रमु क्रमु क्लमु त्रसि त्रुटि लशः यशोनुपसर्गात् संयसश्च स्वादिभ्यः श्नुः श्रुवः श्रि च अक्षोण्यतरस्यां तनूकरणे तक्षः तुदादिभ्यः शः रुधादिभ्यः श्नम् तनादिक्रियभ्यः उः धिन्विकृण्व्यो रच क्रियादिभ्यः श्ना स्तंभु स्तुम्भु स्कम्भु स्कुम्भु स्क्विभ्यः श्नुश्च हलः श्नः शानज्झौ छन्दसि शायजपि व्यत्ययो बहुलं लिङ्या शिष्यं कर्मवत् कर्मणा तुल्यक्रियः तपस्तपः कर्म कस्यैव न दुह स्नुनमां यक्चिणौ कुशिरजोः प्राचां श्यन् परस्मैपदं च धातोः तत्रोपपदं
सप्तमीस्थं कृदतिं वासरूपो स्त्रियां कृत्याः तव्यत् तव्या नीयरः अचोयत् पोरदुपधात् शकिसहोश्च गद मद चर यमश्चानुपसर्गे अवद्य पण्य वर्या गर्ह्य पणितव्या निरोधेषु वह्यं करणम् अर्यः स्वामी वैश्ययोः उपसर्या काल्या प्रजने अजर्यं संगतम् वदः सुपि क्यप्च भुवो भावे हनस्तच एति स्तु शास् व्रि द्रि जुषः क्यप् ऋदुपधात् चाकृति चृतेः ईचखनः भ्रियो संज्ञायाम् मृजेर्विभाषा राजसूय सूर्य मृषोद्य रुच्य कुप्य कृष्ट पच्याव्यथ्याः भिद्योध्यौ नदे पुष्य सिद्ध्यौ नक्षत्रे विपूय विनीय जित्या मुञ्ज कल्क हलिषु प्रत्यपिभ्यां ग्रहेः पदास्वैर्बाह्या पक्ष्येषु च विभाषा कृवृषोः युग्यं च पत्रे अमावस्य दन्यतरस्यां छन्दसि निष्टर्क्य देवहूय प्रणीयोन्नीयोच्छिष्य मर्यस्तर्याध्वर्य खन्य खान्य देवयज्ञा पृच्छ्य प्रतिशीव्य ब्रह्मवाद्य भाव्यस्ताव्योपचाय्य प्रीडानि रिहलोर्ण्यत् ओरावश्यके आसु यु वपि रपि लपि त्रपि चमश्च आनाय्यो नित्ये प्रणाय्यो सम्मतौ पाय्य सान्नाय्य निकाय्य धाय्या मान हविर् निवास सामिधेनेषु क्रतौ कुण्डपाय्य सञ्चाय्यौ अग्नौ परिचाय्योपचाय्य समूह्याः चित्याग्नि चित्ये च ण्वल्त्रिचौ नन्दी ग्रहि पचादिभ्यो ल्युणिन्यचः इगुपधज्ञा प्रीकिरः कः आतश्चोपसर्गे पा घ्रा ध्मा धेट् दृशः शः अनुपसर्गा लिम्प विन्द धारि पारि वेद्यु देजि चेति साति साहिभ्यश्च ददाति दधात्योर्विभाषा ज्वलिति कसन्तेभ्योऽणः श्याद्व्य धास्रु संस्रवतीर्ण वसा वहरि लिह श्लिष श्वसश्च दुन्योरनुपसर्गे विभाषा ग्रहः गेहेकः शिल्पिनिष्वन् गस्थकन् ण्युट् च हश्च व्रीहिकालयोः प्रुसृल्वः समधिहारे वुन् आशिषि च इति प्रथमः पादः। द्वितीयः पादः कर्मण्यण् वावापश्च आतोनुपसर्गे कः सुपि स्थः तुन्दशोकयोः परिमृजापनुदोः प्रेदाज्यः समीख्यः गापोष्टक् हरते रनुद्यमनेच् वयसि च आङि ताच्छील्ये अर्हः स्तम्भकर्णयोः रमिजपोः शमिधातोः संज्ञायाम् अधिकरणे शेतेः चरेष्टः भिक्षा सेना दायेषु च पुरोग्रतोग्रेषु सर्तेः पूर्वे कर्तरि क्रियो हेतु ताच्छील्यानुलोम्येषु दिवा विभा निशा प्रभा भास्कारान्तानन्तादि बहु नान्दी किम लिपि लिबि बलि भक्ति कर्तृ चित्र क्षेत्र संख्या जंघा बाह्वहर्यत् तद्धनुररुषु कर्मणि भृतौ न शब्द श्लोक कलह गाथा वैर चाटु सूत्र मंत्र पदेषु स्तंभ शकृतोरिन् हरतेर् धृतिनाथयोः पशौ फले ग्रहि रात्मं भरिश्च छन्दसि वन सन रक्षि मथाम् एजेः खश् नासिका स्तनयोर्ध्मा धेटोः नाडी मुष्ट्योश्च उदिकूले रुजिवहोः वहाभ्रे लिहः परिमाणे पचः मितनखे च विध्वरुषोस्तुदः असूर्य ललाटयोर्दृशितपोः उग्रं पश्येरम्मद पाणिन्धमाश्च
प्रियवशे वदः खच् द्विष परयोस्तापेः वाचि यमो व्रते पूः सर्वयोर्दारि सहोः सर्वकूलाभ्र करीशेषु कषः मेघर्ति भयेषु क्रियः क्षेम प्रिय मद्रेण च आशिते भुवः करण भावयोः संज्ञायां भ्री त्री वृजि धारि सहि तपि दमः गमश्च अन्तात्यन्ताध्वदूर पार सर्वानन्तेषु डः आशिषि हनः अपे क्लेशतमसोः कुमार शीर्षयोर्णिनिः लक्षणे जायापत्योष्ट अमनुष्य कर्त्रिके च शक्तौ हस्ति कपाटयोः पाणिघ ताडघौ शिल्पिनि आढ्य सुभग स्थूल पलित नग्नान्ध प्रियेषु च्यर्थेष्वच्छ्वौ क्रियः करणे ख्युन् कर्तरि भुवः खिष्णुच् खुकयं स्पृशो नुदके क्विन् ऋत्विन् दध्रिक् सत् दिगुष्णि गञ्चु युजि कृञ्चाञ्च त्यदादिषु दृशो नालोचने कञ्च सत्सु द्विष द्रुह दुह युज विद भिदच्छिद जिनीराजा मुपसर्गेऽपि क्विप् भजोण्विः छन्दसि सहः वहश्च कव्य पुरीश पुरीष्येषु ञ्युट् हव्येनन्तः पादम् जन सन खन क्रम गमो विट् अदोनन्ये क्रव्ये च दुह कब्घश्च मन्त्रे श्वेत वहोक्थ शस्पुरोडाशो ण्विन् अवेयजः विजुपे छन्दसि आतो मनिन् क्वनिब् वनिपश्च अन्येभ्योऽपि दृश्यन्ते क्विप् च स्थः क च सुप्यजातौ णिनिस्ताच्छील्ये कर्तर्युपमाने व्रते बहुलमाभीक्ष्ण्ये मनः आत्ममाने खश्च भूते करणे यजः कर्मणि हनः ब्रह्म भ्रूण वृत्रेषु क्विप् बहुलं छन्दसि सुकर्म पाप मंत्र पुण्येषु क्रियः सोमे सुयः अग्नौ चेहे कर्मण्यज्ञाख्यायां कर्मणीनि विक्रियः दृशेः क्वनिप् राजनि युधि क्रियः सहे च सप्तम्यां जनेर्डः पंचम्यामजातौ उपसर्गे च संज्ञायाम् अनौ कर्मणि अन्येष्वपि दृश्यते निष्ठा सुयजोर्न्वनिप् जीर्यते रत्रिन् छन्दसि लिट् लिटः कानज्वा क्वसुश्च भाषायां सद वस श्रुवः उपेयिवान नाश्वाननूचानश्च लुङ् अनद्यतने लङ् अभिज्ञापचने लृट् न यदि विभाषा साकाङ्क्षे परोक्षे लिट् ह शश्वतोर्लङ् च प्रश्ने चासन्न काले लट् स्मे अपरोक्षे च ननौ पृष्ठ प्रतिवचने नन्वोर्विभाषा पुरि लुङ् चास्मे वर्तमाने लट् लटः क्षत्रिशान चाव प्रथमा समानाधिकरणे संबोधने च लक्षण हेत्वोः क्रियायाः तौ सत् पुंयजोः शानन् ताच्छील्य वयोवचन शक्तिषु चानश् इंधार्योः शत्र कृच्छ्रिणि द्विषो मित्रे सुयो यज्ञ संयोगे अर्हः प्रशंसायाम् आक्वेस् तच्छील तद्धर्म तत्साधुकारिषु त्रिन् अलङ्क्रिय निराक्रिय प्रजनोत्पचोत् पतोन्मद रुच्य पत्रप वृतु वृधु सहचर इष्णुच् णेश्छन्दसि भुवश्च ग्लाजिस्थश्च घ्स्नुः त्रसि गृधि धृषि क्षिपेः कुनुः शमित्यष्टाभ्यो घिनुन् सम्प्रिचानुरुधान्य माङ्यस परिसृसंसृज परिदेवि संज्वर परिक्षिप परिरट परिवद परिदह परिमुह दुष द्विष द्रुह दुह
युजा क्रीड विविच त्यज रज भजाति चरापचरा मुषाभ्याहनश्च वौ कष लस कत्थ स्रंभः अपेचलशः प्रे लप श्री द्रु मथ वद वसः निंद हिंस क्लिश खाद विनाश परिक्षिप परिरट परिवादिव्याभाषा सूयो वुञ देवी कृशोश्चोपसर्गे चलन शब्दार्थाद कर्मकाद युच अनुदात्ते तश्च हलादेः जुचंक्रम्य दंद्रम्य श्री गृधि ज्वल शुच लश पत पदः क्रुध मंडार्थेभ्यश्च नयः सूद दीप दीक्षश्च लश पत पद स्था भू वृष हन कम गम श्रीभ्य उकञ जल्प भिक्ष कुट्ट लुंठ वृंगः शाकन प्रजोरिनिः जी द्रि क्षिवि श्रीण्व माव्यथाभ्यमपरि भू प्रसूभ्यश्च स्पृहि गृहि पति दयि निद्रा तंद्रा श्रद्धाभ्य आलुच दा धेट सि शदसदो रुहु श्रीघस्यदः क्मरच भंज फास मिदो घुरच विधि विदिच्छिदेः कुरच इण नश जी सर्तिभ्यः क्वरप् गत्वरश्च जागुरूकः यज जप दशाम यंगः नमि कंपिस्म्य जस कम हिंस दीपोरः सनाशंस भिक्ष उहु विन्दुरिच्छुः क्याच्छन्दसि आद्रि गम हन जनः किकिनौ लिट् च स्वपितृशोर नजिं श्रीवन्द्योरारुः भियः कृ लुकनौ स्थेश भास पिस कसो परच्छ यश्च यंगः भ्राज भास धुर्वि द्युतोर्जि प्री जु ग्रावस्तुवः क्विप् अन्येभ्योऽपि दृश्यते भुवः संज्ञान्तरयोः विप्रसंभ्यो ड्व संज्ञायाम् धः कर्मणि स्ट्रन् दाम्नी शस यु युज स्तु तुद सी सिच मिह पत दश नहः करणे हलसूकरयोः पुवः अर्ति लू धू सु खन सह चर इत्रः पुवः संज्ञायाम् कर्तरि चर्षि देवतयोः यीतः क्तः मति बुद्धि पूजार्थेभ्यश्च इति द्वितीयः पादः तृतीयः पादः उणादयो बहुलम् भूतेऽपि दृश्यन्ते भविष्यति गम्यादयः यावत् पुरा निपातयोर्लट् विभाषा कदा कर्ह्योः किं वृत्ते लिप्सायाम् लिप्स्यमान सिद्धौ च लोडर्थ लक्षणे च लिंग चोर्ध्व मौहूर्तिके तुमुन्वुलौ क्रियायाम् क्रियार्थायाम् भाववचनाश्च अणकर्मणि च लृट् शेषे च लृटः सद्वा अनद्यतने लुट् पद रुज विष स्पृशो घञ श्री स्थिरे भावे अकर्तरि च कारके संज्ञायाम् परिमाणाख्यायाम् सर्वेभ्यः इङश्च उपसर्गेरुवः समी यु द्रु दुवः श्रीणी भुवो नुपसर्गे वौ क्षु श्रुवः अवोदोर्नियः प्रे द्रु स्तु स्रुवः निरभ्योः पूल्वोः उन्योर्ग्रह क्रीधान्ये यज्ञे समी स्तुवः प्रेस्त्रो यज्ञे प्रथने वाव शब्दे छंदो नाम्नि च उदिग्रहः समिमुष्टौ परिण्योर नीणोर द्यूताभ्रेषयोः परावनुपात्यय इणः व्युपयोः शेतेः पर्याये हस्तादाने चेरस्तेये निवास चिति शरीरोपसमाधारेष्वादेश्च कः
संघे चानौत्तराधर्ये कर्म व्यतिहारे णच् स्त्रियाम् अभिविधौ भाव इनुण् आक्रोशे वन्योर्ग्रहः प्रेलिप्सायाम् परौ यज्ञे नौवृधान्ये उदि श्रयति यौति पू ध्रुवः विभाषाङि रुप्लुवोः अवेग्रहो वर्ष प्रतिबन्धे प्रेवणिजाम् रश्मौ च वृणोते राच्छादने परौ भुवो वज्ञाने एरच् रीदोरप् ग्रह व्री द्रि निश्चिगमश्च उपसर्गेदः नौण च व्यधजपो रनुपसर्गे स्वनः सोर्वा यमः समुपनिविषु च नौ गद नद पठ स्वनः पणो वीणायां च नित्यं पणः परिमाणे मदोनुपसर्गे प्रमद सम्मदौ हर्षे समुदो रजः पशुषु अक्षेषु ग्लहः प्रजने सर्तेः वह संप्रसारणं च न्यभ्युपविषु आंगी युद्धे निपान माहावः भावेनुपसर्गस्य हनश्च वधः मूर्तौ घनः अंतर्घनो देशे अगारैक देशे प्रघणः प्रघाणश्च उद्घनोत्याधानम् अपघनोऽङ्गम् करणे यो विद्रुषु स्तम्भे कच परौघः उपघ्न आश्रये संघोद्घौ गण प्रशंसयोः निघो निमितम् द्वितः त्रिः ट्वितो थुच् यज याच यत विच्छ प्रच्छ रक्षो नङ् स्वपो नन् उपसर्गे घोः किः कर्मण्यधिकरणे च स्त्रियां तिन् स्था गा पा पचो भावे मंत्रे वृषेश पच मन विद भूवीरा उदात्तः ऊति यूति जूति साति हेति कीर्तयश्च व्रजयजोर् भावे क्यप् संज्ञायां समज निषद निपत मन विद शुञ् शीं भृगिणः क्रियः श च इच्छा अप्रत्ययात् गुरोश्च हलः षड्भिदादिभ्यों चिन्ति पूजि कथि कुंभि चर्चश्च आतश्चोपसर्गे न्यास श्रन्थो युच् रोगाख्यायां ण्वुल् बहुलम् संज्ञायां विभाषाख्यान परिप्रश्नयोरिञ् च पर्यायात् हर्णोत्पत्तिषु णुच् आक्रोशे नय्यनिः कृत्यल्युटो बहुलम् नपुंसके भावे क्तः ल्युट् च कर्मणि च येन संस्पर्शात् कर्तुः शरीर सुखम् करणाधिकरणयोश्च पुंसि संज्ञायां घः प्रायेण गोचर संचर वह व्रज व्यजापन निगमाश्च अवे त्रिस्त्रोर्घञ् हलश्च अध्याय न्यायोद्याव संघाराश्च उदङ्कोनुदके जालमानायः खनो घ च ईषद् दुः सुषु कृत्स्रा कृत्स्रार्थेषु खल् कर्तृ कर्मणोश्च भूक्रियोः आतो युच् छन्दसि गत्यर्थेभ्यः अन्येभ्योऽपि दृश्यते वर्तमान सामीप्ये वर्तमानवद्वा आशंसायां भूतवच्च क्षिप्रवचने लृट् आशंसावचने लिङ् नानद्यतनवत् क्रियाप्रबन्ध सामीप्ययोः भविष्यति मर्यादावचने परस्मिन् कालविभागे चानुहोरात्राणां परस्मिन् विभाषा लिङ् निमित्ते लृङ् क्रियातिपत्तौ भूते च वोताप्योः गर्हायां लडपि जात्वोः विभाषा कथमि लिङ् च किं वृत्ते लिङ् लृटौ अनवक्लृप्त्य मर्षयोर किं वृत्तेऽपि किं किलास्त्यर्थेषु लृट् जातु यदोर्लिङ् यच्च यत्रयोः गर्हायां च चित्रीकरणे च शेषे लृडयदौ उताप्योः समर्थयोर्लिङ् कामप्रवेदने कच्चिति संभावने लमिति चेत् सिद्धा प्रयोगे विभाषा धातौ
संभावन वचने यदि हेतु हेतुमतोर्लिंग इच्छार्थेषु लिंग लोटौ समान कर्तृकेषु तुमुन लिंग च इच्छार्थेभ्यो विभाषा वर्तमाने विधि निमंत्रणामंत्रणाधीष्ट संप्रश्न प्रार्थनेषु लिंग लोट च प्रैषाति सर्ग प्राप्त कालेषु कृत्याश्च लिंग चोर्ध्व मौहूर्तिके स्मे लोट अधीष्टे च काल समय वेलासु तुमुन लिंग यदि अर्हे कृत्य त्रिचश्च आवश्यकाधमरण्ययोर णिनिः कृत्याश्च शकिलिंग च आशुषि लिंग लोटौ कुतिच कुतौ च संज्ञायां मांगिलुंग स्मोत्तरे लंग च इति तृतीयः पादः। चतुर्थः पादः धातु संबंधे प्रत्ययाः क्रियासमभिहारे लोट लोटो हिस्वौ वाचतध्वमोः समुच्चयेन्यतरस्यां यथा विध्यनुप्रयोगः पूर्वस्मिन् समुच्चये सामान्यवचनस्य छन्दसि लुंग लंग लिटः लिंगर्थे लेट उपसंवादाशंकयोश्च तुमर्थे से नसे सेन क्षे कसे नद्यै अध्ययन कद्यै कध्यैन शद्यै शध्यैन तवै तवेन तवेनः प्रयै रोहिष्यै अव्यथिष्यै दृशे विख्ये च शकी णमुल कमुलौ ईश्वरे तोसुन कसुनौ कृत्यार्थे तवै केन केन्यत्वनः अवचक्षे च भावलक्षणे स्थेन क्रिय वदि चरि हु तमि जनिभ्यस्तोसुन श्रीपितृदोः कसुन अलंखल्वोः प्रतिषेधयोः प्राचां त्वा उदीचां मांगो व्यतिहारे परावर योगे च समान कर्तृकयोः पूर्वकाले आभीक्षणीये णमुल च न यद्यनाकांक्षे विभाषाग्रे प्रथम पूर्वेषु कर्मण्याक्रोशे क्रियः खमुय स्वादुमि णमुल अन्यथैवं कथमित्थंसु सिद्धा प्रयोगश्चेत् यथा तथयोर सूया प्रतिवचने कर्मणि दृशिविदोः साकल्ये यावति विन्दजीवोः चर्मोदरयोः पूरेः वर्ष प्रमाण ऊनोपश्चास्यान्यतरस्यां चेलेक्नोपेः निमूल समूलयोः कषः शुष्क चूर्ण रूक्षेषु पिशः समूलाकृत जीवेषु हन क्रिय ग्रहः करणे हनः स्नेहने पिशः हस्ते वर्ति ग्रहोः स्वे पुषः अधिकरणे बन्धः संज्ञायां कर्त्रोर्जीव पुरुषयोर्नशि वहोः ऊर्ध्वे शुषि पूरोः उपमाने कर्मणि च कषादिषु यथा विध्यनुप्रयोगः उपदंशस्तृतीयायां हिंसार्थानां च समान कर्मकाणां सप्तम्यां चोपपीड रुध कर्षः समासत्तौ प्रमाणे च अपादाने परीप्सायां द्वितीयायां च स्वांगे ध्रुवे परिक्लिश्यमाने च विषि पति पदि स्कन्दां व्याप्यमाना सेव्यमानयोः अस्यति त्रिशोः क्रियान्तरे कालेषु नाम्न्या दिशि ग्रहोः अव्यये यथाभिप्रेताख्याने क्रियः क्त्वा णमुलौ तिर्यच्यपवर्गे स्वांगे तस्प्रत्यये कृभ्वोः नाधार्थ प्रत्यये च्वर्थे तूष्णीमि भुवः अन्वच्यानुलोम्ये शक धृष ज्ञा ग्ला घट रभ लभ क्रम सहार्हास्त्यर्थेषु तुमुन् पर्याप्ति वचनेष्वलमर्थेषु कर्तरिकृत भव्य गेय प्रवचनीयोपस्थानीय जन्याप्लाव्यापात्या वा लह कर्मणि च भावे चाकर्मकेभ्यः तयोरेव कृत्य क्त
खलर्थाः आदिकर्मणि क्तः कर्तरि च गत्यर्था कर्मक श्लिष शीं स्थास वस जन रुह जीर्यतिभ्यश्च दाशगोघ्नौ संप्रदाने भीमादयो पादाने ताभ्यमन्यत्रोणादयः क्तोऽधिकरणे च द्रव्य गति प्रत्यवसानार्थेभ्यः लस्य तिप्तस्झि सिप्थस्थ मिप्वस्मस् तातां झ थासाथां धमिड् वहि महिं टित आत्मने पदानां टेरे थासहसे लिटस्तधयो रेशिरेच् परस्मै पदानां णल तुसुस्थल थुस णल्वमाह विदो लटो वा ब्रुवः पंचानामादित आहो ब्रुवः लोटो लंग्वत् एरुः सेर्ह्य पिच्च वा छन्दसि मेर्निः आमेतः सवाभ्यां वामौ आडुत्तमस्य पिच्च एत ऐ लेटो डाटौ आत ऐ वैतोऽन्यत्र इतश्च लोपः परस्मैपदेषु स उत्तमस्य नित्यं इतः इतश्च तस्थस्थमिपां तां तं तामः लिङः सीयुट् यासुट् परस्मैपदेषु दात्तो ङिच्च किदाशिषि झस्य रन् इटोत् सुट् तिथोः झेर् जुस् सिजभ्यस्त विधिभ्यश्च आतः लङः शाकटाय नस्यैव द्विषश्च तिंक्षित् सार्वधातुकम् आर्धधातुकम् शेषः लिट् च लिङाशिषि छन्दस्युभयथा इति तृतीयोऽध्यायः।